नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायात् समुद्धृतः 43 श्लोकः। दोषैरेदैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। अथ श्लोकस्य अस्य पदच्छेदः। दोषैः एदैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माः च शाश्वताः। अथ श्लोकस्य अस्य अन्वयः। कुलघ्नानां वर्णसङ्करकारकैः एदैः दोषैः शाश्वताः जातिधर्माः कुलधर्माः च उत्साद्यन्ते। अथ श्लोकस्य सारांशः। कुलनाशकानां एतेषां पापकर्मभिः जातिमिश्रं सम्भूय जातिधर्माः कुलधर्माः च विनश्यन्ति। धन्यवादः।